नमस्काराः सुहृदः सिद्धान्तकौमुद्याः द्वादि प्रकरण पाठे भवतां सर्वेषां स्वागतम् अस्ति। अद्य अष्टचत्वारिंशदधिकशततमः पाठः प्रारभ्यते। विगते पाठे कृपु सामर्थ्ये इति धातोः रूपाणि लट् लकारम् आरभ्य लुङ् लकार पर्यन्तम् उक्तानि। ततः अग्रे लृङ् लकारः रूपाणि वक्तुम् अवशिष्टानि तानि इदानीम् उच्यन्ते। जानन्ति भवन्तः लृङि लकारे स्व प्रत्यय विषये परस्मैपदं विकल्पेन भवति। किमस्ति सूत्रं? परस्मैपद विधानार्थं सूत्रं किमस्ति? लृङि लकारे वृद्भ्यः स्या सनोः स्या विषये परस्मैपद पक्षे उदित्वात् विकल्पेन प्राप्तस्य इडागमस्य निषेधोऽपि भवति। केन केन भवति निषेधः? सूत्रं किमस्ति? न वृद्भ्यश्चतुर्भ्यः। परन्तु एते सूत्रे प्रवर्तते कृपु सामर्थ्ये इति धातोः प्राग्। कृपु सामर्थ्ये इति धातोः कृते तु लुटि च क्लिपः इति परस्मैपद विकल्प विधानार्थं सूत्रमस्ति। किंच स्यसनोः तासश्च इडागम निषेधाय सूत्रमस्ति तासी च क्लिपः इति। अत्र लृङि लकारे तासी च क्लिपः इति सूत्रेण इडागम निषेधो भविष्यति। अवगतम्? परस्मैपदं विकल्पेन भवति लुटि च क्लिपः इति सूत्रेण परस्मैपदे इडागम निषेधो भवति तासी च क्लिपः इति सूत्रेण। एवं च यथा लृटि तथा लृङि त्रिविधानि रूपाणि भवन्ति। परस्मैपद पक्षे एकम् इटः नित्य निषेधात्, आत्मनेपद पक्षे इड विकल्प सत्वात्, इडागम पक्षे एकम्, इडागमाभाव पक्षे एकम्। एवं च त्रिविधं रूपम् अस्ति। प्रथमं परस्मैपद पक्षे रूपं वक्तव्यम्। किम्? अकल्प्स्यत्, अकल्प्स्यताम्, अकल्प्स्यन्, अकल्प्स्यः, अकल्प्स्यतम्, अकल्प्स्यत, अकल्प्स्यम्, अकल्प्स्याव, अकल्प्स्याम। आत्मनेपद पक्षे इडागम सत्वे अकल्पिष्यत, अकल्पिष्येताम्, अकल्पिष्यन्त, अकल्पिष्यथाः, अकल्पिष्येथाम्, अकल्पिष्यध्वम्, अकल्पिष्ये, अकल्पिष्यावहि, अकल्पिष्यामहि। इडागमा भावे अकल्प्स्यत, अकल्प्स्येताम्, अकल्प्स्यन्त, अकल्प्स्यथाः, अकल्प्स्येथाम्, अकल्प्स्यध्वम्, अकल्प्स्ये, अकल्प्स्यवहि, अकल्प्स्यामहि। एवं च कृपु सामर्थ्ये इति धातोः रूपाणि सर्वेषु लकारेषु सम्पूर्णानि, पूर्णतया सर्वाणि रूपाणि उक्तानि। अग्रे अस्ति गणसूत्रं। किं? वृत्। वृत् इत्यस्य अर्थः वृत्तः, संपूर्णः। समाप्त्यर्थ को यो वृत्त धातुः, धातूनाम् अनेकार्थत्वात् वृतु वर्तने यह धातुः उक्तः स अनेक न केवलं वर्तनार्थकः अपितु समाप्त्यर्थकोऽपि। तो समाप्त्यर्थकात्
वृत धातु कर्तरी अर्थे क्विपि प्रत्यये क्विपः सर्वापहारी लोपे रूपम भवति वृत। तस्य अर्थः कहा जाता है वृत अर्थात वृत्तः। वृत्तः इत्यत्रापि स एव वृत धातुः तस्मिन् एव कर्तरि अर्थे प्रत्ययः परंतु अत्र प्रत्ययः वर्तते क्तः। क्तः प्रत्ययः यद्यपि भावकर्मणोः भवति तयोरेव कृत्यक्त खलर्थाः इति सूत्रेण तयोः भावकर्मणोः एव के भवन्ति कृत्य प्रत्ययाः क्तः प्रत्ययः खलर्थाश्च प्रत्ययः। अत्र क्तः प्रत्ययः अस्ति सः यद्यपि भावकर्मणोः प्राप्तः परन्तु अत्र कर्तरि वर्तते। केभ्यश्चित् धातुभ्यः क्तः प्रत्ययः कर्तरि अर्थे अपि भवति अधिकरणे अर्थे अपि भवति। तत्र सूत्रमस्ति गत्यर्था कर्मक श्लिष शींग स्थास वस जन रुह जीर्यतिभ्यश्च। अनेन सूत्रेण किं भवति गत्यर्थकादिभ्यो धातुभ्यः अक्तः प्रत्ययः कर्तरि अर्थे भवति। यथा गत्यर्थकः गम धातुः तस्मात् गम धातुः कर्तरि अर्थे तवतुः प्रत्ययो भवति। तवतु प्रत्यय रूपं भवति गतवान् गतवती गतवत् त्रिषु लिंगेषु। तथैव गत्यर्थकात् गम धातोः अक्तः प्रत्ययः अपि कर्तरि अर्थे भवति। कर्तरि अर्थे अपि भवति भावकर्मणोः अपि भवति। कर्तरि अर्थे क्तौ प्रत्यये गतः रामो वनं गतः रामो वनं गतवान् द्विविधम् अपि प्रयुज्यते। तथैव अकर्मकः यः धातुः तस्मादपि क्तः प्रत्ययः कर्तरि अर्थे अपि भवति। समाप्त्यर्थकः यः वृत् धातुः सः अकर्मकः अतः तस्मात् कर्तरि अर्थे क्तः प्रत्यये वृत्तः इति रूपम्। तस्य अर्थः कः समाप्तः संपूर्णः संजातः। कः संपूर्णः संजातः द्युतादिः गणः संपूर्णः संजातः। द्युति दीप्तौ इत्यारभ्य कृपु सामर्थ्ये इत्येतावत् पर्यन्तं कः गणः आसीत् द्युतादिः। येभ्यः लुङि अंग प्रत्ययो भवति पुषादि द्युताद्य लृदितः परस्मै पदेषु इति सूत्रेण द्युद्भ्यो लुङि इति सूत्रेण आत्मने पदं भवति। तते द्युतादयः संपूर्णाः संजाताः। किंच द्युतादिषु एव अंतर्गणः वर्तते वृतादिः वृतुवर्तने सह वृतादिः अपि संपूर्णः वृद्भ्यः सनोः इति स्यो विषये सन विषये च परस्मैपदं भवति न वृद्भ्यश्चतुर्भ्यः इति इन निषेधो भवति। येभ्यः वृतादिभ्यः एते कार्ये भवतः स वृतादिः अपि संपूर्णः। अत्रैव द्युतादिः अपि संपूर्णः वृतादिः अपि संपूर्णः। अग्रे के धातवः सन्ति उच्यते अथ त्वरत्यन्तास्त्रयोदश अनुदात्तेतः शितश्च। अग्रे त्रयोदश धातवः सन्ति घटचेष्टायाम् इत्यारभ्य त्वरत्यन्ताः अर्थात त्वरा संभ्रमे इति धातु पर्यन्तम् त्रयोदश धातवः सन्ति। ये अनुदात्तेतः सन्ति। अनुदात्तेत्वात् अनुदात्तङ्गित आत्मनेपदम् इति आत्मनेपदं भवति।
किंच एते धातवः शीतः अपि सन्ति। प्रत्येकम धातौ इत्संज्ञकः शकारः नैव अनुशक्तः एकत्रैव उक्तम एते त्रयोदश धातवः सन्ति शीतः तेन शीत्व प्रयुक्तम यत् कार्यम तद एभ्यः धातुभ्यो भवति। कृत प्रकरणे वक्ष्यते षिद्भिदादिभ्यो षिद्भ्यः भिदादिभ्यश्च धातुभ्यः अंग प्रत्ययो भवति। सित्तु प्रयुक्तम कार्यम वर्तते अंग प्रत्यय कृत प्रकरणे वक्ष्यते। तर्हि त्रयोदशसु धातुषु प्रथमः धातुः वर्तते घट चेष्टायाम। चेष्टायाम अर्थे घट धातुः अस्ति आत्मनेपदी अस्ति अतः अस्य रूपाणि भवन्ति लटि लकारे घटते घटेते घटन्ते घट से घटे थे घटत्वे घटे घटावहे घटामहे। लिटि धातुर्द्वित्वे घट इत्यस्य अभ्यास कार्ये घकारस्य कुहोश्चु इति चुत्वे झकारे झकारस्य अभ्यासे चर्च इति जस्त्वे जकारे रूपाणि भवन्ति जघटे जघटाते जघटिरे जघटिषे जघटाते जघटिद्वे जघटे जघटिवहे जघटिमहे। लुटि घटिता घटितारौ घटितारः घटिता से घटिता साथे घटिता द्वे घटिता हे घटितास्महे घटितास्महे। लिंगी घटिष्यते घटिष्येते घटिष्यन्ते घटिष्यसे घटिष्येते घटिष्यद्वे घटिष्ये घटिष्यावहे घटिष्यामहे। लोटे घटताम घटेताम घटन्ताम घटस्व घटेताम घटध्वम घटई घटावहै घटामहै। लंगी अघटत अघटेताम अघटन्त अघटथा अघटेथाम अघटध्वम अघटे अघटावहि अघटामहि। विधिलिंगी घटेत घटेयाताम घटेरन घटेथा घटेयाताम घटेध्वम घटेय घटेवहि घटेमहि। आशीर्लिंगी घटिशिष्ट घटिशीयास्ताम घटिशीरन घटिशिष्ठा घटिशीयास्थाम घटिशीध्वम घटिशीय घटिशीवहि घटिशीमहि। लुंगी अघटिष्ठ अघटिशाताम अघटिशत अघटिष्ठा अघटिशाताम अघटिध्वम अघटिषि अघटिष्महि अघटिस्महि। लृंगी अघटिष्यत अघटिष्येताम अघटिष्यन्त अघटिष्यथा अघटिष्येताम अघटिष्यध्वम अघटिष्ये अघटिष्यावहि अघटिष्यामहि। एवं घट धातोः सर्वाणि रूपाणि निगदितानि। घट चेष्टायां घटते घटादयो मितः इति वक्ष्यमाणेन मित् संज्ञा। अग्रे वचनम् इदम् आयास्यति किं घटादयो मितः त्रैभुवादि प्रकरणे घटाधीन धातून् उक्त्वा इदं गणसूत्रम् आयाति घटादयो मितः। तस्य अर्थः कः? ये घटादयः धातवः सन्ति ते मित् संज्ञकाः भवन्ति। यथा घटादीनां त्रयोदश धातूनां षित् संज्ञा उक्ता तस्य फलम् अंग प्रत्ययः वर्तते तथैव घटादयो ये धातवः ते मितः सन्ति मित् संज्ञकाः सन्ति। मित्वस्य किं फलम्? यथा षित्वस्य फलम् अंग प्रत्ययः कृत्सु वक्ष्यते तथा मित्वस्य फलं किमस्ति?
तत्र फलम् उच्यते तत्फलं तु णौ मितां ह्रस्वः इति चिर्णमुलोर् दीर्घोऽन्यतरस्याम् इति च वक्ष्यते फलं वक्ष्यते अग्रे एकं फलं मितां ह्रस्वः किं भवति अनेन सूत्रेण णौ प्रत्यये परे मितां मित् संज्ञकानां धातूनाम् उपधा ह्रस्वो भवति निचि प्रत्यये परे यथा घट धातुः अस्ति मित् संज्ञकः अस्ति अस्मात् निचि प्रत्यये णिचः णित्वात् उपधायाः अकारस्य वृद्धिर्भवति वृद्धौ कृतायां घाटी इति रूपं जायते तत्र णिचि प्रत्यये परे मितां ह्रस्वः इत्यनेन धातोः मित्वात् उपधायाः आकारस्य वृद्ध्यासंजातस्य ह्रस्वो भवति आकारस्य ह्रस्वे कृते घट इ घटी इति रूपं जायते तस्मात् लटि ण्यन्तात् घटयति इति रूपं भवति तो मितां ह्रस्वः इति ह्रस्वेन घटयति इति रूप सिद्धिः घटयति विघटयति घटयति श्लेषयति विघटयति विश्लेषयति घटयति योजयति विघटयति विश्लेषयति पृथक पृथक करोति सर्वेषु अर्थेषु भवति घटचेष्टायाम् इति अर्थः अर्थस्तु उपलक्षणं भवति धातूनाम् अनेके अर्थाः भवन्ति ये अर्थाः सन्ति तेषु तेषु सर्वेषु अपि अर्थेषु मितां ह्रस्वः इत्यनेन उपधायाः ह्रस्वो भवति तस्य उदाहरणं घटयति विघटयति इति भिन्न भिन्नेऽपि अर्थे